ज्ञान वृद्धः अनुभव सिद्धश्च टी श्रीनिवासाचार्य वर्यः शास्त्राणि रचयति स्वयमेव संगणक प्रयोगेण प्रसारयति शास्त्र वचनानि अंतरजाल नियोगेन संरक्षयति संस्कृतं युवजन मध्ये नित्यं शास्त्र कथा कथनेन प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना अपि स्वकीये मन की बात इति कार्यक्रमे विद्वद्वरेण्यस्य टी श्रीनिवासाचार्य वर्यस्य संस्कृत तमिल भाषयोः पुस्तक विरचनस्य एका अद्भुता प्रेरणादायिका कार्यशैली सुतराम द्योतिता श्लाघिता च। श्रीनिवासाचार्य स्वामी जी संस्कृत और तमिल के विद्वान है। वो अब तक करीब 16 आध्यात्मिक ग्रंथ भी लिख चुके हैं, लेकिन कंप्यूटर आने के बाद उन्हें जब लगा कि अब तो किताब लिखने और प्रिंट होने का तरीका बदल गया है, तो उन्होंने 86 साल की उम्र में, 86 की उम्र में कंप्यूटर सीखा, अपने लिए जरूरी सॉफ्टवेयर सीखे। साथियों, श्री टी श्रीनिवासाचार्य स्वामी जी का जीवन इस बात का प्रत्यक्ष प्रमाण है कि जीवन तब तक ऊर्जा से भरा रहता है जब तक जीवन में जिज्ञासा नहीं मरती है, सीखने की चाह नहीं मरती है। अहर निशम संस्कृत सेवा सपर्या परेण आगम शास्त्राणाम रहस्योद्घाटन परेण च महामनीषिणा टी श्रीनिवासाचार्य वर्येण परिपाल्यते विशिष्टाद्वैत सिद्धान्तः आचार्य वेदांत देशिकस्य च शास्त्राज्ञा एष एव आचरति नित्यं प्राचीन ग्रंथानां स्वाध्यायं संपादयति च प्रतिदिनं नित्यं याज्ञिक क्रियां किंच करोति बुद्धिं निर्मलां सामाजिकानां अध्यापन क्रियया समुपदेश विधानेन च निश्चयेन भारतीय ज्ञान परंपरा अस्ति संरक्षिता। टी श्रीनिवासाचार्य सदृशानां विदुषां तपश्चर्यया कर्तव्य निष्ठया च वयो वृद्धः युवजन प्रबोधकः टी श्रीनिवासाचार्य वर्यः वस्तुतः अस्ति वैश्विक चेतना पुंजः शास्त्र शिरोमणिः। वार्तावल्यै सुनीलः जोशी। देववाण्याः कीर्ति प्रसारणे आचार्य वर्यस्य योगदानाय वयं सदैव कृतार्थाः भविष्यामः। आशास्महे यत् एषा लेखनी चिरकालं यावत् भवेद् लेखनरता। सत्यं, संस्कृत प्रसारणे प्रयत्नशीलेभ्यः सर्वेभ्यः विद्वद्भ्यः अस्माकं प्रणतयः। तेषां सतत प्रयासैः एव जगति संस्कृतयशः निरन्तरं संवर्ध्यमानम् अस्ति। समीचीनमुक्तम्। जगति सर्वत्र एव सनातन्यां संस्कृत भाषायां विद्वांसः सन्ति क्रियाशीलाः। अधुना तु संस्कृतज्ञः एव संस्कृतं पठन्ति, एषा धारणा अपि परिवर्तिता। यतः विविध पठनक्षेत्रेभ्यः जनाः संस्कृतक्षेत्रे अपि उत्तमं कार्यं कुर्वन्तः सन्ति। वस्तुतः रुचिः एव प्रवृत्तिं जनयति। एतदृशमेव प्रयासं कुर्वन् अस्ति लन्दनस्थितः चिकित्सकः डाक्टर् प्रवीणकुमारः, यः तत्र संस्कृतप्रचाराय अपि अस्ति समर्पितः। प्रस्तूयते त्रिज्याप्रभागान्तर्भूतः तेन सह एव सम्पादितः एषः विशिष्टसंवादः। तत्र ब्रिटेन देशस्य लंडन नगर्यां प्रतिष्ठित चिकित्सक रूपेण तत्पराय संस्कृत विचिकित्सायाः अपि सहैव परिपालकाय तत्र भवते डॉक्टर प्रवीण कुमाराय सस्वागतं वार्तावल्यां। नमोस्तु। नमो नमः। प्रथमतया वार्तावली वीक्षकेभ्यः नमो नमः। जी महोदय, मम प्राथमिकः प्रश्नः अयं यत् आधुनिक क्षेत्रीयः भवान्, आधुनिक चिकित्सकः भवान्, आधुनिक वैद्यः भवान्, परं कथमिव संस्कृते तत्र स्निग्धमनाः भवान् जातः?
मम विद्यार्थिदशायाम् अध्ययन समये संस्कृत शिक्षको आस्ताम् वेंकटेशाचार्य कट्टिहि ज्ञानप्रसाद महोदय च तयोः प्रभावेण संस्कृत भाषायाम् आसक्ति अधिका जाता। उन्नत व्यासंगार्थम् अहम् इंग्लैंड देशम् आगतवान्। अत्र जनाः इंग्लिश फ्रेंच स्पैनिश लैटिन भाषाणाम् अध्ययने उत्सुकाः आसन्। मम मनसि चिन्तनम् आगतं यत् किमर्थम् अस्माकं भारतदेशे प्रपंचस्य अत्यन्त पुरातन देवभाषायाः संस्कृतस्य विषये तिरस्कार मनोभावः जातः इति। अन्या घटना मम वैद्यकीय स्नातकोत्तर दशायां प्रवृत्ता। जर्मनी देशस्य काचन वैद्या महिला एकस्मिन् दिने आगत्य किञ्चन संस्कृतवाक्यं दत्त्वा तस्य अर्थं विवरयितुं मां विज्ञापितवती। तदा संस्कृतभाषायाः अज्ञानात् अहं बहु लज्जितः अभवम्। तदनन्तरदिनमेव अहं संस्कृतस्य अभ्यासम् आरब्धवान्। तथापि मम प्रश्नः इतः एव सम्बद्धः यत् वैद्यकीय कार्यं निर्वहन् भवान् संस्कृतम् एवं भाषते, तर्हि तदर्थं नाम केवलं श्रवणं केवलं प्रेरणया तु एवं न भवति, केवलं श्रवणेन न भवति, कथञ्चित् अधीतं वा संस्कृतं भवता? अहं गतेभ्यः षड्भ्यः वर्षेभ्यः अहं संस्कृतस्य अभ्यासं कुर्वन् अस्मि। संस्कृतभारत्याः प्रवेश परिचय शिक्षा कोविड परीक्षायां उत्तीर्णः अभवम्। संस्कृतभारत्या प्रयोजितानां कार्यक्रमान् सहायेन व्यावहारिकसंस्कृतज्ञानमपि विगतकालेन विकसितम् अभवत्। अत्रान्तरे आधुनिकानां संस्कृतलेखकानां संस्कृतभाषाणां च परिचयः अपि जातः। सामाजिकमाध्यमे संस्कृतभाषा विषयान् लघुलेखनद्वारा प्रचारयामि प्रसारयामि च। बालकानां बालिकानां च मध्ये बालकथानां संस्कृतमाध्यमेन पाठनमपि करोमि। मम दैनन्दिनक्रमे एकघण्टापर्यन्तं संस्कृत भाषायाः अभ्यासङ्गं करोमि। संस्कृतभाषा वृत्तपत्रिकां संस्कृतपुस्तकानि च पठामि। समकालीन संस्कृतसाहित्यं समकालीनसाहित्यस्य संस्कृतानुवादाः मह्यं बहु रोचन्ते। कन्नडलेखकः एस् एल् भैरप्पवर्येण रचितानि धर्मश्री अनापासि वंशवृक्ष संस्कृतभाषया अनूदितानि पुस्तकानि अहम् अपठम्। श्री जनार्दन हेग्डे विश्वास राधावल्लभ त्रिपाठी बलराम शुक्ला इत्यादीनां लेखकानां संस्कृतानुवादाः पठिताः। अस्माकं धार्मिक उत्सवानां विशेष महत्वोदकं लघुचित्रं संस्कृतभाषया मम पुत्रः सह अकरवम्। अत्र विशेषतः एतेनैव सह मम सम्बद्धः प्रश्नः यत् आधुनिकप्रपञ्चे नाम वैद्यकीयक्षेत्रे संस्कृतस्य ज्ञानं कथमिव उपयोक्तुं शक्यम् इति स्वानुभवपुरस्सरं यथा भवदीयः अनुभवः स्यात् तथा किमपि विशदं यदि विज्ञापयति अस्मदीयदर्शकान् भवान् तर्हि वरं भवेत्। बहु समीचीनप्रश्नम्। अहं वैद्यकीयक्षेत्रे रक्तार्बुदस्य अस्थिमज्जारोपणस्य बोन् मरो ट्रान्स्प्लाण्ट् इति तज्ञः अस्मि। स्मृतिरोगस्य उपशमनाय संस्कृतभाषायाः अभ्यास उपयोगी भवति इति वैज्ञानिकाः वदन्ति। अस्माकं देशे मधुमेह डायबिटीस् रक्तनिपीडा हैपर् टेन्शन् हृदयरोगाणां समस्या अधिकतरं रोगनिवारणाय योगं प्राणायां च बाल्यावस्थायामेव अनुसरामः चेत् आगामिनि दशके भारतीयानां स्वास्थ्यविषये विशेष प्रगतिः भवेत् इति मम चिन्तनम्। अधुना अस्माकं पूर्वजैः उल्लिखितानां विषयाणां चरकसंहितादिषु ग्रन्थेषु स्थितः ज्ञानराशेः च अध्ययनं संस्कृतज्ञानापुरस्सरमेव कर्तव्यम् इति मम अभिप्रायः। बहु सम्यक् सुविस्तृतं भवता बहु किमपि तत्र संक्षिप्य परं बहु किमपि सम्यक् व्याख्यायितम्। अग्रिमः प्रश्नः मम यत् देशे अथवा विदेशेषु अपि निवसतां भारतीयानां मध्ये संस्कृतभाषायाः प्रसारः यथा कथञ्चन जायते एव, परन्तु भवान् यतः स्वयमेव तत्र ब्रिटेन् देशे निवसति अथवा भारतं प्रति अपि आगच्छति एव, तर्हि संस्कृतेन सह एवं संयुक्तः भवान् अस्ति, परन्तु भवतः मनसि अपि यथा सर्वं दर्शं भवतः किमपि तत्र दृष्टं स्यात् यत् विशेषप्रयत्नाः एवं विधाः करणीयाः, तर्हि ते के सन्ति प्रयत्नविशेषाः ये संस्कृतज्ञैः संस्कृतसंस्थाभिः अथवा अस्माभिः सर्वैः संस्कृतप्रियैः परिपालनीयाः?
कार्यनिमित्तं विद्याभ्यासार्थं च बहवः भारतीयाः प्रपञ्चसानेकेषु देशेषु निवसन्ति स्वदेशे पाश्चात्यदेशे च निवसतां भारतीयानां मध्ये संस्कृतभाषायाः प्रचारणं करणीयम् विदेशेषु संस्कृतभाषायाः आसक्तिः अधिकतरा अस्ति अद्यत्वे पाश्चात्यदेशीयाः अपि संस्कृतभाषाम् अध्येतुं बहुधा उत्सुकाः वयं जानीमः संस्कृतभाषायाः आन्दोलनं सामाजिकमाध्यमेन करणीयं कोविड महामारी समये अपि संस्कृतभारत्याः मध्ये सहस्राधिकाः जनाः संस्कृतम् अध्येतुं पञ्जीकरणं कृतवन्तः इति महते सन्तोषाय इङ्ग्लैण्ड् ऐर्लैण्ड् देशे काश्चन शालाः संस्कृतभाषां व्यावहारिकभाषाम् इव पाठयन्ति सत्यं GCSE इङ्ग्लैण्ड् देशे GCSE परीक्षामपि संस्कृतभाषाम् ऐच्छिकरूपेण योजिता एवम् अद्य आन्लैन् माध्यमेन अस्माकं देशस्य संस्कृतशिक्षकाः विदेशेषु निवसतः आसक्तान् पाठयन्ति आगामिवर्षे एतत् आन्लैन् पाठनम् इतोपि अधिकं वर्धिष्यते इति मम अभिप्रायः विविधासु वृत्तिषु स्थिताः संस्कृतासक्ताः स्वयं प्रेरणया संस्कृतभाषायाः अभ्युत्थानार्थं प्रयत्नं कुर्वन्तः सन्ति ते सर्वे सान्स्क्रिट् अम्बासिडर् एवं संस्कृतभाषा सन्देशहरणः इति प्रोत्साहनीयाः अस्तु जी सम्यक् महोदय अन्तिमः मम प्रश्नः यत् भवतः मातृभाषा कन्नडभाषा इति यथा ज्ञातवान् अहं तत्र भवन्तः अथवा अन्येपि सर्वे अस्मादृशाः जनाः सर्वे जानन्ति यत् भारतीयभाषाणां तत्र भारतीयभाषाणां संस्कृतेन सह यः सम्बन्धः अस्ति सः सर्वथा दृढीयान् अस्ति वस्तुतः मूलं संस्कृतम् इति उच्यते एव परन्तु बहवः सन्ति समाजे ये संस्कृतं नाम क्लिष्टं संस्कृतं कठिनम् इति वदन्ति तर्हि नाम तेषां जनानां या शङ्का अस्ति इयम् एषा इयं शङ्का एषा शङ्का यत् वस्तुतः संस्कृतं क्लिष्टं तर्हि एतदर्थं किं प्रतिकाररूपेण भवदीयं कथ्यं भवेत् बहु सम्यक् प्रश्नम् अहं कन्नडभाषायाः अभ्यासेन 60% संस्कृतपदानि ज्ञातवान् मलयाळदिशु काचन भारतीयभाषासु अधिकतानि संस्कृतपदानि सन्ति सर्वाः अपि भारतीयभाषाः संस्कृतात् एव आविर्भूताः इति सुनिश्चितम् एतत् ये जनाः संस्कृतभाषायाः विषये तिरस्कारमनोभावं प्रदर्शयन्ति तैः अवश्यं ज्ञातव्यं यत् सर्वासु भारतीयभाषासु संस्कृतमूलानि पदानि सन्ति एव इति उदाहरणार्थं कर्णाटकमण्डले इञ्जिनियर् इति व्यवहारपदवी अभियन्ता इति कन्नडपदेन निर्दिश्यते संस्कृतभाषायाः पदं न तु कन्नडभाषायाः पदं बहवः जनाः तादृशानि तथ्यानि न जानन्ति एवमेव अस्माकं दिनोपयोगिव्यवहारभाषायां बहूनि संस्कृतपदानि उपयुज्यन्ते भारतीयभाषासु लभ्यमानानि उत्तमानि पुस्तकानि गतेषु दशकेषु संस्कृतभाषया अनूदितानि एतेन प्रयत्नेन संस्कृतभाषा लिङ्क् लाङ्ग्वेज् एवम् अनुबन्धभाषा इति विकसितं प्राप्स्यति संस्कृतं मृतभाषा क्लिष्टभाषा इति ये मन्यन्ते तेषां मतं मिथ्या तेषां मतं सत्यदूरम् इति प्रतिपादयितुम् अस्माभिः प्रयत्नं कर्तव्यः बाल्यावस्थायामेव 5 ष्णां वा भाषाणाम् अभ्यासं कर्तुं सामर्थ्यं भवति इति अंशः वैज्ञानिकरीत्या प्रमाणितम् अस्ति प्राथमिकशालायां संस्कृतभाषां व्यावहारिकरूपेण पाठयामः चेत् आगामिनि दशके संस्कृतभाषा एव समग्रेपि भारते व्यावहारिकभाषा भवितुम् अर्हति इति मम अभिप्रायः यथा इस्रेल् राष्ट्रे हिब्रू भाषा व्यावहारिकी भाषा सदैव संस्कृतभाषा अपि भारते व्यावहारिकी भाषा गृहभाषा च भविष्यति इत्यर्थः नास्ति कोऽपि सन्देहः बहु शोभनं डाक्टर् प्रवीणकुमारवर्य वस्तुतः भवदीयं संस्कृतसम्भाषणपरं कौशलम् अथवा कौशल्यं यत् अत्र दृष्टिं गतम् अभवत् सर्वेषां पुरःसरं वस्तुतः एतत् नूनं प्रेरयेत् बहुविधान् जनान् इति अहं पुनरपि भवत्कृते धन्यवादान् ज्ञापयामि नमो नमः नमो नमः